தசகம் 81. காளிந்த ஆதி பரிக்ரஹ பாரிஜாத ஹரணம் சஹ. ஸ்னிக்தா முக்தாம் சததி தமைதாம் வாலயன் சத்யபாமாம் யாதோ பூய சகலகலுதயா யஜ்ஞசேனி விவாஹம் பார்த்த பிரீத்தே புனரபிமனா காஸ்திதோ ஹஸ்தி பூர்யாம் சக்கரப்பிரஸ்தம் புரமபி விபோ சம்ஹிதா யாகதோ பூ பத்ராம் பத்ராம் பவதவரஜா கௌரவேணார்த்தியமானாம் தத்பாவாசா தாமஹிருத குஹனா மஸ்கரி சக்ரசூனோ தத்ரம் கிருத்தம் பலமனுநயன் பார்த்தியக்சாசேன சார்த்தம் சக்கரப்பிரஸ்தம் பிரேயசகமுதே சத்யபாமா சகாய தத்ர क्रीडन् அபிசயமுனா கூலதிருஷ்டாம் கிரகீத்வா தாம் காலிந்தம் நரகமகவ காண்டவ பிரீணிதாக்னி பிராத்ருத்ரஸ்தா பிரணய விவசா தேவ பைத்ரைஷ்வசேயி ஆக்யம் மத்தியே சபதி ஜஹ்ருஷே மித்ரவிந்தாமவந்தி சத்யம் கத்வா புனருதவஹோ நன்ன சின்னந்தனாம் தாம் பத்வா சப்தாபீச விருஷவரா சப்தமூர்த்தி நிமேஷாத். பத்ராம் நாம பிரதுருதரதே தேவசந்தர்த்தனாத்யா தத்சோதர்யாம் வரத பவத சாபி வைத்ரஸ்வசேயும் பார்த்தாயைர ஸ்ருதிலவனம் தோயமாத்ராபிலக்ஷ்யம் லக்ஷ்மீ ஸ்வித்தா சபரமஹிருதா லக்ஷ்மணாமத்ர கன்யா அஷ்டாவேவம் தவ சமபவன் வல்லபா சஸ்திரமத்யே சுத்ரோதத்தம் சுரவிதிகரா பௌம சிருஷ்டிதானி ஸ்மிருத்தாயாதம் பக்ஷி பிரவரமதிருட சத்வமாகோமயோः அவ்வக்னங்கவாமா முபவனிமர பாரதீ பவனம் விபன்னன்னும் துர்காணி திரிடிதபிருதனா சோணிதராசை பூர்வம் தாப பிரகஜயோ துஷ்குமார்த சோணிதபுரம் முரஸ்வாம் பஞ்சாசே ஜலதி வனமத்யாதூதபதத சசக்ரே சக்ரேண பிரதிலதி சிரா மங்ஷுபவதா சதுர்ந்தந்தைர்தந்தா வலபதி அபிருந்தான சமரம் ரதாங்கேன சித்வா நரகமகரோ தீர்ண நரகம் சுதோ பூமியா ராஜ்யம் சபதி பகதத்தே சதனயே கஜஞ்சைகம் தத்வா பிரஜகயிதநாகார்ஜுனிஜபுரி கலேனாபத்தானா ஸ்வகதமனசாம் ஷோடச புனः சஹஸ்ராணி ஸ்ரீணாமபிசரணாரசம் சவிபுலா பௌமாத்ருக்குண்டலம் தததிதரே தாதும் பர்யோததிவம் சரக்ரத்யார்மை ஹிம்சம் தைதயா தித்ருஷி தத்தஹ்ரீயா ஹ்ருத்வா லப்தரம் ஷா பிபதிதம் ஜித்வேந்திரமப்யாகம தத்து ஸ்ரீமதோஷ இத்ருசயி வியாக்துமே வாக்ருதாः கல்பத்ரம் சத்யபாமா பவனபுவிநிஜ தய்யஷட்சாஸ்ரயோஷா ஸ்வீகிருத்ய பிரத்யகாரம் விபுதமகுபலர் லாலயன் கேலிவேகை ஆச்சார்யா நாரதலோகி ததவிதததி தத்ர தத்ராபிகேஹே பூய சர்வாசு கூர்வன் தசதனயான் பாஹி வாதாலயேச. தசகம் 82. பாணயுத்த மிருக மோக்ஷசக. பிரத்யும்னோ ருக்மணிஹே சகலு தவ கலா சம்பருணாஹ்ரதஸ்த்வம் ஹத்வாரத்யா சகாப்தோ நிஜபுரமஹர. तृक्मिज्ञां सदन्यां तत्पुत्रोदानरिन्दो गुणनिधिरवहत् रोसनां रुक्मपौत्री यत्रात्वाहोकदस्वं न्यवधि मुसलना रुक्मवीद्युतवैरात्। बाणस्य साबपलिदस्य सहस्रबाहो माहेश्वरस्य महिता दुहिता किलोषा तत्रौत्रमेन मृदत्तमतुरडप्पपूर्वं स्वप्नेन भूय भगवन् विरहा दुराभू योगीन्दम सकुला खलु चित्रलेखा तस्यारगी विलगति तरुणानशेषा तत्रा निरुत्तमुषया विदितं निसायाः आनेष्टुयोगबलतो भवतो निगेधान्। कन्यापुरे दैदया सुगमारमन्तं सैनं कदञ्जन बबन्धुषि सर्वबन्धो श्रीनारदोक्त तदुदन्दनुरन्धरुक्षै तं तस्य शोणिपुरं युधि भृन्यरुन्धा। पूरी बलाचैलपरयदुहृदनादोऽस्य भगवान् समम्बूदावारै अदुबलमसङ्गं निरुरुदे महाप्राणो बाणो जडितयुयुदानेन युयुदे गुहप्रत्युम्नेन तमहि पुरन्द्रा जगडिषे। निरुन्दाशेषास्रे मुमुषितावतरणकिरिसे त्रिदाबूदाबीदा प्रथमकुलवीरा प्रमदिदा परास्कन्दस्कन्ध कुसमपरचाण सशिवः सगुं पाण्डो पाण्डं नवमिव पाले नासु बिबदे। साबानां पञ्चसत्या प्रसवमुखपते छिन्नसाभेदपाणे व्यर्थे यादे समेदो ज्वरपतिरसनै अज्वरी ध्वजवर्णे ज्ञानी स्तुत्वा तदत्वा तव सरिदशुषा विद्वरं सज्वरेगा प्रायो नञ्जानबन्धो विसबहुदमुषा रौद्रषष्टो हि रौद्रा। पाणं नानायदोक्रं पुनरिपतितं दर्भदोषात् विदन्वन् निर्लोनाशेषदोषं सबति बुबुदुषा चङ्करेणोपगीत तद्वासाशिष्टबाहु विदयमुभयतो निर्भयं तत्प्रियं तं मुक्त्वा तत्तत्ममानो निजपुरमगन सा निरन्तसहेष्य। मुहुस्त्वाच्चक्रं मृणमजयो नन्दहरणे यमं पालानीदो तव दहनवनो निलसघं विधिं वत्सत्येद्य गिरिशिमिह पाणस्य समरे विभो विश्वोत्कर्षी तदयमवतारो जयति दे। विजरशाकृगलासवपुत्रधं निर्गरण्यं त्रिदिवालयमाभयन् निजजदेन बीजभक्तिमनुत्तमा मुपदिशन् भवनेश्वर पाहि माम्। दशकं 83 पौण्ड्रहवद विविधवतसः। रामो तदा गोकुलगणपरमात्मशक्तेः हूदानुपेद यमुना तमुने मदान्ते स्वैरं समारमधिसेवकबाधमूढो दूतं नियुक्त तव पाण्डव वासुदेव नारायणो हमवदीन इहास्मि भूमो तत्से किल त्वमिममागलक्षणानि उद्धृज्जनानि शरणं व्रजमामि दित्वा दूतो जगाद सकलै हसितः सभाया। तूदे दयादवधियादवसैनिकस्त्वं यादो ददर्चितविभ किल पौण्ड्रीयं तापेन वक्षसि कृदाङ्गमनलप्यमूल्य श्रीकौस्तुभं मकरकुण्डलपीतचेलं कालायसं निजसुदर्शनमस्य दोष्य कालानलोत्करकिरेण सुदर्शनेन शीशं सगर्तितममर्तितसास्यसेना तन्मित्रकाशिपशिरो विसगर्त। जाल्येन पालकि गिरा पिगलाहमेव श्रीवासुदेव इति रूढमदिचिरं स सायुज्यमेव भवदैक्यदाखदोऽभूत् को नाम कस्य सुकृतं कथमित्यवेयान् काशीश्वरः स धनयोधसुदक्षिणाख्यः सर्वं प्रभूज भवते विहिता विचारः कृत्यानलं कमपि पाणरणाब्धिभीतैः भूतैकजन्न विवृतैः सममन्यभुञ्जैः तालप्रमाणचरणामखिलं दहन्तीं कृत्या विलोक्य सखितैः कथितोऽपि वैरैः द्युद्योत्सवे किमपि नो सलितो विभोत्वं प्रासस्वदमासु विससर्जितकालचक्रम् अभ्योपदत्यमिति तां निभवन्महास्त्रे आहेदि वितृतवती खलु क्रोरकृत्या रोषासुदक्षणमिदक्षणशेष्टिदं तं पुब्लोषचक्रमभिकासि पुरिमाददीक्षात् सकल विवदो रक्षोकादे कृदोपकृति पुरा तव ददुकलया मृत्युं प्राप्तुं तदा कलदां कथा नरकसि शिवो देशे क्लेशं सृजन्नरकान्दिदे जडितजलिनायुत्यन्नत्तापबाधतलाहद साम्बं कौरत्रपुत्री हरणनियमदं सान्त्वनात्रिकुरूणा यादत्वद्वाक्यरोषा त्रिदकरिनगरो मोसयामास राम। देगात्या पाण्डवेयै ऋतियदुभृतनां नाम सुत्वं तदानीं तं तां दुर्बोधलीला भवनपुरपते தாபசாந்தியை நிஷேவே. தசகம் 84 சமந்த பஞ்சக யாத்ரா பந்து மித்ராதி சமாஹம்ச. क्वचित तपो नभोरकाले पुरिणेदकृतवर्मकासुनूनु यदुकुलमहिलावृतस्त्रिदीधं समुगादोऽसि समञ्ज पञ्चगाख्यं बहुधरजनदाहिदाय तत्र त्वमपि पुनविनिमज्ज तीर्थधोऽयं द्विजगणपरिमुक्तवित्तराशिः सममिलादिगुरुपाण्डवादिमित्रैः तव खलु दयिता जनैः समेधाः त्रिदपदसूदद्वैकाडभक्तिभारा तदुदित भवद हार्तिप्रभारैः अतुमुदिदे सममन्यभामिनीभिः तदनु स भगवन्निरीक्षको बाह नदिकुदुकादुपकम्यमानयित्वा शिरधरविरहादुतुरङ्गरेघा पशुभवधूसरसं तनन्वयासि सबदि सबवदीक्षणोत्सवेन प्रमुषिदा मनकृतं निधिमिग्निनाम् अतिरसपरिमुक्तकञ्जुलीगेः परिसय हृदये यदेरकुसेन्यलैषी निजपुरनगलैः पुनः पुनर्मेः समुभगधैर्यदि विलम्बनाद्भूत् इति कृतपरिरम्भणे द्वयित्राः कदिविवसा कलिराधिकानिलिल्ये अभगतरविराख्यदास्तधाधाः रहसि विदाय तदाद तत्त्वबोधं परमसुगसिदात्मगोहमात्मे युदयदुवस्फुटमेव सेदसीदि सुकरपहरिच्छतो वियोगः किमपि पुरा भवदुत्पबोधदैसे समभवतमुत परं तु दासाः परमसुगैयमयी भवद्विचिन्ता मुनिवरमैः सद्वदा पित्राः तुरसमया भुवनाभिरच्छमानै द्वयि सदि किमितं सुबन्धरैत्रै युरुहसिदै रवियाजितस्तदासौ सुमहति यजने विदायमाने प्रमुदिदिदमिर्जने सहैव गोपा यदुजनमहितास्त्रिमासमत्रं भवदुनुषङ्गरसं पुरेव बेजु व्यभगमसमये समेद्य राधां दृढमुगहूह्य निरीक्ष वीदकेदा प्रमुदिदिहृत्यः पुरं प्रयादः भवनपुरेश्वर पाहि मां कदेप्य। दशकं 85 जरासन्दवद शिशुबालवदसः। तदो मगधभूपृदो शिरनिरोधसंक्लेशितम् अदाष्टकदयादुद विदयमीश भूमिप्रदाम् अनाथचरणायते कमपि पूरुषं प्राहिणो तया सदसमागत क्षपणमेव किं भूयसा इयासुरभिमागतं तदनु नारदोदीरिदा युधिष्ठिरमगोत्यमा उभयकार्यपर्याकुलः विरक्तजयिनो स्मरा उभयसिद्धिरित्येतवे ससुक्षिणिजसैः समं पुरमियेदयौधिष्ठिरी अशेषदयिधायिते द्वै समागते धर्मजो विजित्य सहजैर्मही भवदपाङ्गसंवार्तिदै श्रियं निरुपमां वहन् अहह भक्तसासायिदं भवान् तमविभागते गृहीतवान् स भीमार्जुनं गिरिव्रजवरं पुरा तदनु देवभूयं त्रियो ययास समरोत्सवं दिविजमीक्षणे तन्मकदा अपूर्णसूर्दं धमं भवनजेन सङ्क्रामयन् निरीक्ष सह जिष्णुना त्वमभिराजयुत्वा स्थितः अचान्दसमरोत्तदं विडवपाडना संजया निपात्य जरसस्सुदं भवनजेन निष्पाडितम् विमुच्य निबदीन्मुदा समनगृह्य भक्तिं परा तिदेशिदहदस्पृहा अभिसदर्मुगुप्तैव प्रसकृषियुधिष्ठिरे तदनुराजयूयात्वरं प्रसन्नवरदबीभव सकलराजकव्याकुलम् त्वमप्ययि जगत्पदे द्विजपदा विनोद्य ज्वातिकं सहर्त किमकथ्यते नृपवरस्य भाग्यो नदी तदस्सवनकर्मणि प्रवरमर्घ्यभूजाविदं विचार्य सह देव वा कनुगदस्तधर्मात्मज व्यदत्त भवदे मुदा सदति विश्वभूतात्मने तदा सुसुरुमानुषं भुवनमेव तृप्तिं ददौ ततः सपदि सेदिपो मुनिब्रवेषु दृष्टे स्वहो सभाजयति गोजड पशुपदुरूढं इति द्वै स दुर्वसो विदधिमुत्तमन्नासना तुदा पदुदुदायुध समभवन्दमुं पाण्डवा निवार्य निजपक्षः अभिमुखस्य वित्पेषिण त्वमेव जहृषे शिरो तनुजतारिणा स्वारिणा जानोत्हृदयलब्धया सततसिन्धया शुद्धदी दया स परमे गता अमृतयोगिनां दुर्लभा तदसुमहिदेधया कृद्वरे निरूढे जनो ययो जयति धर्मजो जयति कृष्ण इद्यालवन् कलसदुसुयोधनो तुदमनास्तसप्तान् श्रियः मयापि दशपामुगे स्थलमजलप्रामदप्रमी तदा हसितमुत्थितं त्रिपदनन्दना भीमयो रभाङ्गकलया विभो किमपि तावदुजृम्भयन् तराबनिराकृते सपदि नाम बीजं भवन् जनार्दनमरुत्पुरी निलय पाहि मामामयात्. दशकं 86 साल्बलाधिपद भारतयुद्धं सह साल्वो भैष्मी विवाहे यदुपलविजद चन्द्रचूडात्विमानं विन्दन् सौवं समायी दैवसति गुरुमो तत्पुरीमप्यपाक्षी प्रत्युम्नस्तं निरुन्दन् निगल यदुपडै न्यक्रही दुक्रवीर्यं तस्यामात्यं द्युमन्दं व्यजनि समर सप्तविंशन्त्यहान्त. तावत्तं रामशाली त्रिविधमुपगत खण्डितप्रैक्षयैन्यं सौभेशं तं निरुन्द शशिकिल कदया सार्गमप्रंसयते मायातादं जहिंस्य अभितव पुरद तत्त्वया वीक्षणार्थं नाज्ञीयत्याहुरेका तदितमभवदं व्यासयेवंशदीत क्षिप्ता सौभं कदा चूर्णितमुहदनी तौ मङ्क्षुसाल्वेऽपि चक्रे नोत्कृत्ते तन्दवक्त्रे प्रसवमयि वदन् अप्यमुञ्जे कदा ते गौदं ह्योहादसेवा अभिसुकृतनिद शैत्यवत्पारवैक्यं सर्वेषामेष पूर्वं द्वरीकृतमनसा मोक्षणार्थो बधार दय्यायादे तजादे कुलुगुरसदसि चूदके संयधाय ग्रन्थन्त्यायाज्ञसेन्या सकरुणमकृदा सेलमालामनन्दाम् अन्नान्दप्राप्रसादांस सजमुनिसगित द्रौपदी सिन्धिदोद प्राभसागानन्दमं स्नन् मुनिगणमृदा तृप्तिदं मन्दवाने युद्धाद्योगेदमन्द्रे मिलति सतिवृद फल्गुनेन त्वमेक कौरव्ये तत्तसैन्य करिपुरमगमो दैत्यकृत् पाण्डवार्थम् भीष्मद्रोणाधिमन्ये तव खलु वसने धिक्कृति कौरवेण व्यावृण्वन् विश्वरूपं मुनिसदसि पुरी क्षोभयित्वा कदो भू जिष्णोस्त्वं कृष्णसूद खलु समरमुगे बन्धुकादेः दयालुं किन्नं तं वीक्ष वीरं किमितमयि सगे नित्ययोगो यमात्मा कोवत्य गोत्रहन्दा तदिह वदभियं प्रोज्यमय्यर्पितात्मा धर्मं युद्धं सरेदि प्रकृतिमनयदा दर्शयन् विश्वरूपं भक्तोदंसेद भीष्मे तव तरणिपर क्षेपकृत्यैकशक्ते नित्यं नित्यं विभञ्जत् ययुधसमधिगं प्राप्तसादे सपार्ते निःशत्रत्वप्रतिञ्झा विजहतरिवरम् आत्रया क्रोधशाली आदावान् प्राज्ञलीं तं नदशिरसमदो वीक्ष्य मोदादपागा युद्धे द्रोणस्य हस्ति तिरणबहद तेरिदं वैष्णवास्त्रम् वक्षस्या दत्तसक अधिकतरमिह प्राप्तय सिन्धुराजं नागाश्रे कर्णमुक्ते क्षितिमवनमयन् केवलं कृत्तमौली तत्रे तत्राभिपार्थं किमव न हि भवान् पाण्डवा नामकार्षी युद्धादौ तीर्थकामी सकलु हलधरो नैमस क्षेत्रमञ्जन् अप्रद्युद्धायिसूद क्षयकृतसुदं तत्पदे कल्पयित्वा यज्ञग्नं वल्खलम्बर मणिपरिदलयन् स्नातिदोराणरान्दे सम्प्राप्तो भीमदुर्यो धनरणमसमं वीक्षया यादपुरीन्द्ये संसुप्तप्रौपदीय क्षपणहतधियं द्रौण्यमीत्यत्वदुक्त्या तन्मुक्तं ब्राह्मशस्त्रं समहृदविजयो मौलिरत्नं सजह्रे उच्चित्तै पाण्डवाना पुनरभिसवस उत्करागर्भमस्त्रे रक्षन्नङ्कुष्ठमात्र किल जडरमरा चक्रपाणिर्विभो त्वम् धर्मौघं धर्मसूनो अभिततदिखिलं सन्दमृत्युश्च भीष्मा। त्वं पञ्चद्भक्तिभूम्नै हविसपत्ययौ निष्कल ब्रह्मभूयं संयाज्यादास्वमेते श्रीपिरतिमहिदै धर्मजं पूर्णकामं सम्प्राप्तो तारकां त्वं भुवनभिरपते पाहि मां सर्वरोगात्। दशकं 87 कुसेल वृत्तान्तः। कुसेल नाम भवदश्रीदीयधां कदससान्दीपनिमन्दिरे द्विज त्वदेकरागेण धनादिनिस्पृहोः दिनानि निन्ये प्रसमीगृहाश्रमी समानिशीलोऽपि तदीयवल्लभाः तदैव नो सिद्धजयां समेयिषि कदाचिदूसे पदवृद्धिलब्धये रमापदि किन्न सहा निषेव्यते इति हृदोऽयं प्रेयाशुदात्रिः जुसुप्तमानोऽपि तदेन मात्मः तदा तदालोकनकुस्तकात्ययौ वहन् पडान्दे पृथुगानुभायनं कदोऽयमाश्रं मयि पवित्रपूरी गृहेषु दैव्या भवनं समेयिव प्रवच्च वैकुण्ठमिभावनिर्भृतं तवानि सम्भावनयाद् किं पुनः प्रबोधितं प्रेयासबीजितं करे गृहीत्वा कदय पुराकृतं यतीन्द्रनार्तनं गुरुदारसोदिदै अपूर्तवर्षं ततमश्रिगानने त्रिबाजुषे स्म पृथकं फलादद प्रहृष्टमुष्ट्य सकृदासिदेद्दया कृतं कृतं नन्व्यदेदि सम्प्रमाद् रमाखिलोभेत्यकरं मृदो ददे भक्तेषु भक्तेन समानतस्मया पुरीं वसन्नेकसां महासुखं पदापरेत्योत्रविणं विनाययौ विचित्ररूप तव कल्पनुग्रह यति ह्यया शिष्यमतया यजाच्युतोः वदामि पर्या किमधिव्रजन्नसो त्वदुग्धिलालिसमिदमग्ननीत्पुरः क्रमादपच्चन्मणिदीभ्रमालयं किं मार्गविभ्रंस इति प्रमक्षणं गृहं प्रविष्टा सददर्च वल्लभा सखी परीदा मणिहेमभूषिता बुबोधसत्त्वकरुणा महाद्भुतं सरत्नशालासु वसन्नभि स्वयं समन्न भक्ति परो मृदं व्ययौ त्वमेव मापूरित भक्तवाञ्छितो मरुत्पुराधीसहरसमेकधान्। दशकं 88 श्रीसन्तानगोपालः। प्रागेवाचर्यपुत्रा हृदिनसमनया स्वयशसूनुभीषा काङ्क्षन्दया माधुरुक्त्या सुतलभुवि बलं प्राप्यतेनाचिदस्त्वं तादुच्चाबातिरण्यान् विदकसिबुभवा सौरिजां कंसभग्ना आनीयैनान् प्रदार्चै सबवदमनयदा पूर्वपुत्रान् मरीसे। श्रद्धेव इति श्रुतं द्विजेन्द्रं बहुलास्वं निवृतं स भक्तिपूर्णं युवदत्मनुमक्रहीदु कामोः मिथिलां प्रापदितापसै समेधे कच्चन् विमूर्तरुभयोर्युगपन्निकेधः एकेन पूरि विभवै विहितोपचारा अन्येन तत्ति निवृतैः स फलदो ननाच्यै तुल्यं प्रसेदित तदा दशमुक्त्यभाव्या। भूयो तत्पारवाद्यं द्विजतनयमृतिं तत्प्रलानाभिधीत्वं को वा दैवं निरुन्द्य इति किल कथयन् विश्ववोढोऽभ्यसोढा जिष्णो कर्वं विनेदुं द्वयिमनुजधिया कुण्डिताञ्जस्य बुद्धि तत्तारूढां विधातुं परमतमपद प्रेक्षणे नेदिमन्ये नष्टा अष्टास्य पुत्रा पुनरपि तवधु भिक्षया कष्टवाद। स्पष्टो जादा जनाना मद तदवसरे भारगा मा बपार्थ मैत्राया तत्र शोधीसौ नवमसुदमर्दौ विप्रवर्यप्ररोदं श्रुत्वा चक्रे प्रदेज्ञा अबहृदसा सन्निवेक्षे कृशानुं मानिस्वत्वामपृष्ट द्विजनिलयकदो पाणजालैर्महास्त्रै वृन्दानासूदिकेहं पुनरभिसहसा दृष्टनष्टे कुमारे। यां यां मैत्रीं तदान्या सुरवरनगरी विद्यया सात्यसत्यो मोगद्योगपदीष्या कुतभुजि भवदा सस्मितं वारिदो भू सार्तं तेन प्रदीशं दिशमधिजीवना स्यन्दनेनाभिहादो लोकालोकं व्यदीद तिमिरपरमदो चक्रदाम्ना निरुन्दन् चक्रं सुक्लिष्टदृष्टं स्थितमदविजयं पश्य बचेदिवारम् पारे त्वं प्राददर्श किमहितमसां दूरदूरं पदं ते तत्रासीनं भुजङ्गादि पशयनतले दिव्यभूषा ददात्यै आवीदं पीतसेलं प्रदिनजवलत श्यामलं श्रीमदङ्गं मूर्तीनामीचिधारां परमिह तिसृणा मेघमर्तं श्रुतीना त्वामेव त्वां परात्मन् प्रियसहसहिते नेमितक्षेमरूपं युवामामेव त्वा अधिकविवृतान्तर्हृदये विबन्धौ सन्दृष्टं स्वयमहमहार्षं विजसुधा न एदं त्राखेदा निधि खलु विदीर्णान् पुनरमो द्विजायाधायादा प्रणुदमहिमा पाण्डजनुषा। एवं नानाविहारे जगतपि रमयन् वृष्णवंशं प्रभूष्णन् नीजानो यज्ञभेदै अतुलविहृदिभिः प्रीणयन्नेन नेत्रा भूभाराक्षेपपद्मा पदकमलजुषां मोक्षणायावदीर्न पूर्णं ब्रह्मैव साक्षा यदुषु मनुजदा रुक्षिदैस्तं व्यलासि। प्रायेण द्वारबाध्याम् आवृतदयिदधा नारदत्पत्रसात्र तस्मालेभे कदाचि खलु सुकृतनिधि तत्पिता तत्त्वबोधं भक्तानामक्रयासि सकलु मदिमा उत्तवत्पत्त एव प्राप्तो विज्ञानसारं सकिलजनिहदा यादुनास्ते पदर्या सोऽयं कृष्णावतारो जयति तव विभो यत्र सौहार्दभीति स्नेहद्वेषानुराग प्रभृतिभिरतुलै आश्रमै योगभेदै आर्तिं तीर्त्वा समस्ताम् अमृतपदमुग सर्वदा सर्वलोका सत्त्वं विस्वार्तिशान्त्यै भवनपुरपते भक्तिपूर्त्यै सभूया। दशकं 89 वृकासुरकथ भृगुपरीक्षणं सह। रमा जाने जाने यदिह तव भक्तेषु विभवो न सत्यः सम्पत्य तदिह मद कृत्वा दशमिना प्रसादिं कृत्वैव प्रतिशतित काममखिलं प्रसान्देषु बिभ्रन् न खलु भवदीये च्युतिकदा। सत्यप्रसादरुषिदा विदसङ्गरादीन् केचित् विभो निजगुणानुगुणं भजन्त पृष्ठा भवन्ति पदकष्टमधिक्यदृष्ट्याः स्पष्टं विरागसुर उदाहरणं विलासिन्। सगुनुजस्तनु नारदमेघदाः त्रिविधदोषममृच्छदधीश्वरं ससजिदे सकिरीसमुभासितं नदु भवन्तमबन्धुमसाधुषु। तपस्तत्त्वाकोरं सबलकुरि सत्पतमदिने चिरचित्वा सत्य पुरहरमुपताप्य पुरद अधिक्षुत्रं रौद्रं शिरसि करदानेन निधनं जगन्नाथस्वव्रे भवति मुखानां कसुबती। मोक्तां बन्धमोक्तो हरिणपतिरिव प्राप्तवत्सोदरुद्रं दैत्याद्भीत्यास्मदेवो दिशि दिशि वलदे पृष्ठदो तत्तदृष्टि दूष्णीके सर्वलोके तव पदमधिरो क्षन्दमुद्वीक्ष सर्वं दूरादेवाक्त्रदस्वं पडुवडुवभुषा तत्तिषे तानवाय पत्रां ते सागुनेय प्रमसि किमुदना त्वं पिशासस्य वासाः सन्देहस्येन्दुमद्दुक्तौ तव किमु न करो अङ्गुलीमङ्गुमौलौ। इत्थं तत्वाख्यमूढे शिरसि कृतकर शोभदचिन्तपादम् ब्रह्म सोहयवं परोबा सितुरभिसकित शूलिनोऽपि त्वमेव भृगुं किल शिरस्वती निगडवासिनस्तापसा त्रिमोदिषु समाधिचन् नदिगदत्पदां वेदितुम् अयं पुनरनाधर तुजदिष्टरोषे विदौ हरे विसजिहिंसिषौ गिरियातृदेत्मात्मघा। सप्तं भ्रमाङ्गपुविभङ्गजलोचनं त्वां विप्रे विनग्ननधिवेदनमुदोतिदस्त्वं सर्वं क्षमः स मुनिवर्य भवेत् सदा मे त्वत्पादसिक्नमिह भूषणमित्यवादी। निश्चित्य सत्स्त्रुडं दैभक्तभावा सारस्वदा मुनिवरा तदिरे विमोक्षं त्वामेवमच्युत पुनः चदिदोषहीनं त्वद्बोधयैकदनु मे वयं भजामा। जगस्तृष्ट्वा यादौ त्वा निगमनिबहैर्वन्दिपिरवी सुदं विष्णो सच्चे परमसनैदबभुषं परात्मन् मां भूमन् पशुभवनिताभक्यनिवहं परिदाबचान्त्रै भवनपुरवासिन् परिभजे। दशकं 90 विष्णुमहात्मस्थापनम्। भृगुमुनिमोत्मयां परीक्षादिवृद्धेषु शविदविमहत्वं सर्वसर्वादिजैत्रं सदितमिह परात्मन् निष्कलार्वाग्विभिन्नं किमपि यदि बबादं तत्तिरूपं तवैव। मूत्रे यसे परस्ति सव पञ्चकं यत् ब्राहूपरात्मरवभे सदा शिवोऽस्मिन् तत्रेश्वरस्तु सविकुण्डपदत्वमेव वृत्तं पुनर्भजसि सत्यपदे त्रिभागे तत्राभिसद्विगदनं तव विष्णुमाहु तादादु सत्त्वविरलो रजसैव पूर्ण सत्त्वोत्कटत्वमभिशास्ति तमो विकारः शेषादिकच्च तव चङ्करनाम्नि मूर्तौ तं च त्रिमूर्ति अधिगतं परपूरुषं तां सर्वात्मनाभि खलु सर्वमयत्वहेतो संयुत्यभासि नवितोळतभौभिसवत्तो तत्रूपमित्यधिदृढं बहुनं प्रमाणं श्रीशङ्कराभिभगवान् सकलेषु धाव त्वामेव मानयदि यो न हि भक्षपादी त्वन्निष्टमेव स हि नाम सहस्रकादी व्याख्यत्पदत्तुरिवच्च कदिं मूत्रा इति काममुमसा मन्दरास्रः आदौ कलाय सुषुमं सकलेश्वरं तां ध्यानं स निष्कलमतो प्रणवे खलुक्त्वा त्वामेव तत्र सकलं निजगातनान्यम् समस्तसारे स पुराणसङ्ग्रहे विश्वं स्वयं दनिमहैमवर्णयेत त्रिविमूर्तियस्कदपदः पाकवादः परं पदं ते कथितं न शूलिन। यद्ब्राह्मकल्पम् इह भागवतद्विधीय स्कन्दोदिदं वपुरणामृतमी सदात्रे तस्यैव नाम हरिसर्वमुखं जगाद श्रीमाधव शिवपरो विपुराणसारे। ये स्वप्रवृत्त्यनुगुणा किरिसं भजन्ते तेषां फलं हि दृढयैव तदीयभक्त्या व्यासो हि तेन कृतवानितकारिहेतो स्कान्दादिकेषु तव हानिवसोदबाधै भूदात् किरीटमदा वृददत्तवादौ त्रादोर्तवादकदय कलुरोसनार्धा स्कान्दादिकेषु बहवात्र विरुद्धवादा त्वद्दामसात्वभुरिभूत्यपशिक्षणात्या। यत्किञ्जव्यविदुषाभि विभोमयोक्तं तन्मन्त्रशास्त्रवसनाद्वै दृष्टमेव व्यासोक्तिसारमभभागवदोऽवगीतः क्लेशान् विधूय गुरुभक्ति परम्परात्मन्।